अनाद्यानन्दकूटस्थ ज्ञानानन्द चिदात्मने अभूतद्वैतजानाय साक्षिणे ब्रह्मणे नमः नमस्तुतिश्चिरपद्मषण्डमार्तण्डमूर्तये बादरायण संज्ञाय मुनये समवेश्मने नमाम्यभूरि परिवारसम्पदं निरसभूरिं मनुमाधविग्रहम् अनुग्रहं मृदितकालराञ्चनं विना विनायकमपूर्वशङ्करं विना श्री गुरुभ्यो नमः हरिः ओम्। पंचवाटिकायां प्रथमवर्ण के प्रत्यगात्म विषये अज्ञानस्य संबंधः कथं भवति, आत्मनः स्वरूपदृष्ट्या चिदिस्वरूपत्वात् स्वयं प्रकाशस्वरूपे चिदात्मनि अज्ञानतत्कार्याणाम् आविर्भावः एव न भवति स्वरूपस्य अनपायित्वात्। एवं सति पुष्कल सामग्री संपन्ने कार्यं न सिद्ध्यति चेत् तत्र कारणान्तरं वक्तव्यं भवति। प्रकृष्ट प्रकाशे चक्षुरादीनां संयोगे यदि शुक्तिकायाः दर्शनं न भवति तत्र रजतस्य दर्शनं भवति, तत्र कारणं वक्तव्यं किं शुक्तिका दर्शनं न भवति। तत्कारणं तु अनुमानेन अर्थापत्या च चिन्तनीयं भवति। अत्रापि आत्मनि प्रत्यगात्मनः चिदिस्वरूपत्वात् स्वयं प्रकाशस्वरूपत्वात् ब्रह्मस्वरूप अनवभासत कस्मात् कारणात् भवति, इदानीं ब्रह्मस्वरूपस्य ज्ञानं न भवति तत्र कारणं किं भवेत्। अतः अनन्यगत्या यदा शुक्तिकादर्शनाभावे शुक्तिकाया आवरणरूपेण किञ्चित् कल्पनीयं भवति, तत्र प्रकृष्टप्रकाशेऽपि पुष्कलसाधनसम्पन्नेऽपि कार्यं न सिद्ध्यति तदा, तथैव अर्था अत्रापि आत्मन्यपि नैसर्गिक सिद्ध अविद्याशक्तेः कल्पना, अविद्याशक्तिं विना अनवभासः न संभवति। अनेनैव प्रकारेण आत्मज्ञानस्य कल्पनं भवति इति, प्रतिबन्धादेव तस्य अनवभासः, कश्चन प्रतिबन्धः तत्र कल्पनीयः इति सिद्धम्। विवरणेऽपि तदेव प्रकटीकृतं, यदा यथा कार्यं भवति बहिः, यदा भवति कार्यं बहिः तथैव अन्तरपि कर्तुं शक्यते इति, तदेव चिन्तयितुं शक्यते। मूर्तद्रव्यस्य द्रव्यान्तरस्य अभावात् अन्यस्य सम्बन्ध अभावात् आत्मनः स्वरूप अनवभासस्य यत् कारणमस्ति
तदेव अविद्याशक्ति इत्युच्यते। तः तत्र वाक्यं तद्गत निसर्ग सिद्ध अविद्याशक्ति प्रतिबंधादेव तस्य अनवभासः तस्य आत्मनः अनवभासः। अयमेव अविद्या कल्पने कारणमुक्तं तर्कश्च प्रदर्शितः अविद्या अविद्या भवति एव इत्यादि। अतः सा प्रत्यक्षिति ब्रह्मस्वरूप अवभासं प्रतिबध्नाति। अतएव सा प्रत्यक्षिति प्रत्यगात्मनि ब्रह्मस्वरूप अवभासं प्रत्यगात्मनः यथार्थं यथार्थ स्वरूपः ब्रह्मस्वरूप भावः तस्य अवभासं प्रतिबध्नाति तस्य अनवभासं करोति अहंकारादि तद्रूप प्रतिभान निमित्तं च भवति। तथैव कार्यरूपेण अहंकारादि कार्याणां च उत्पत्ति भवति उत्पत्तेः कारणं भवति अहंकारादि कार्योत्पत्तेः कारणमपि भवति एवमेव। एवं द्वयमपि सिद्धं प्रत्यक्षिति स्वरूप अनवभास रूपेण प्रतिबद्धनादीति प्रतिबंधः आवरणरूपेण कार्यं अहंकारादि तद्रूप विक्षेपादीनां च कार्यं भवति। तो एवं अविद्या अविद्या शक्तिः आवरण रूपेण विक्षेप रूपेण अपि कार्यं करोति इति। केवलं आवरणे कृते विक्षेपस्य कारणं पुनः वक्तव्यं भवति। हाँ अतः यदा रज्जु आवृता आवृता रज्जु सर्पादि आकारेण किं प्रकाशते कथं प्रकाशते एवं प्रकाशने कारणं किं इति कारणांतरं वक्तव्यं भवति। अतएव अत्र तद आवश्यकता नास्ति इति प्रदर्शितं। प्रत्यक्षिति ब्रह्मस्वरूप अवभास अनवभासः ब्रह्मस्वरूप ज्ञान से प्रतिबंधः आवरणम् तदेनेव अज्ञानेन अहंकार तद्रूपादीनां प्रतिभासनं च। अतः द्वयमपि भवति कार्यं च एकं आवरणरूपेण पूर्वरूप कारणम् इत्युच्यते अहंकारादीनां तदनंतर जन्म दर्शनात् तद कार्यमित्युच्यते एवमेव अनयो भेदः। अग्रे ननु अग्रहण मिथ्याज्ञान तत्संस्कारेभ्यो अन्यत् अज्ञानं नाम न पश्यामः। प्रश्नः विवरणे अस्ति अग्रहण मिथ्याज्ञान तत्संस्कारेभ्यः इदानीम् अज्ञानं नाम पृथक् वस्तु अस्ति वा न वा इति संशयानः अत्र पृच्छति। अग्रहण मिथ्याज्ञान अग्रहणात् मिथ्याज्ञानात् तत्संस्कारेभ्यः तेभ्यः भिन्नम् अज्ञानं नाम अन्यत् अज्ञानं नाम अग्रहण ग्रहण अभावः अज्ञानं न मिथ्याज्ञान मिथ्याज्ञानमपि अज्ञानं न तद्दत्त विक्षेपकार्यमुच्यते तत्संस्कारा अपि अज्ञानं न इति तद् अन्यत् अज्ञानं भवेत् तद् अन्यत् अज्ञानं नाम न पश्यामः न ज्ञास्यामः। त एव च जीवस्य स्वयं प्रकाशमानमपि ब्रह्मस्वरूप अवभासं प्रतिबध्नन्ति। एते अग्रहण मिथ्याज्ञान संस्काराः तत्संस्काराः अग्रहण मिथ्याज्ञान तत्संस्काराः एव जीवस्य स्वयं प्रकाशमानमपि ब्रह्मस्वरूप अवभासं स्वयं प्रकाशमानमपि ब्रह्मस्वरूप अवभासं एते एव प्रतिबध्नन्ति।
अग्रहण मिथ्याज्ञान तत्संस्कारा प्रतिबध्नन्ति तदा अन्यत् अज्ञानम् अज्ञानस्य कल्पना मास्तु तदा एतत् सर्वं कार्यं दृश्यते अतः तस्यैव ग्रहणमस्तु अन्येषां ग्रहणं नास्तु स्वयं प्रकाशमानमपि ब्रह्मस्वरूपमभासं न प्रतिबध्नन्ति इति एवमेव अस्तु इति तदा पृथक् अज्ञानकल्पने किमपि प्रयोजनं नास्ति इति प्रष्टुरभिप्रायः अग्रहण मिथ्याज्ञानसंस्कार अन्यतमः एतेषु अन्यतमः एव तत् कार्यं करोति अथवा सर्वे मिलित्वा करोति किन्तु अन्यद् अज्ञानं नाम नास्ति इति चतुर्थपदार्थः कोऽपि न अग्रहण मिथ्याज्ञानसंस्कारेभ्यो भिन्नम् अज्ञानं नाम नास्ति तत्र उच्यते न इत्याह सुषुप्त्यादौ इति मूले सुषुप्तादौ च अहंकारादि विक्षेप संस्कार मात्र शेषं स्थित्वा पुनरुद्भवति इत्यतो नैसर्गिकोऽपि अहंकार ममकारात्मको मनुष्यादि अभिमानो लोकव्यवहारो मिथ्याज्ञाननिमित्तः उच्यते न पुनरागन्तुकेन अत्र सुषुप्त्यादीनाम् अनुभवः सुषुप्त्यादीनाम् अनुभवं पश्यामः अहङ्कारादिविक्षेपसंस्कारमात्रशेषं तत्र स्थित्वा सुषुप्तिर्भवति सुषुप्तौ अहंकार आदीनां विक्षेप संस्कारमात्रं संस्कारमात्रशेषं भवति सुषुप्तौ संस्कारशेषस्येव सत्त्वात् तत्र कार्यं किमपि न दृश्यते अहंकारादीनां विक्षेपादीनां च कार्यं न दृश्यते अपि तु संस्कारमात्रं तिष्ठति किं संस्कारस्य तस्य संस्कारस्य स्वभावः कः इत्युक्ते अहङ्कारादिविक्षेपाणां संस्कारः विक्षेपसंस्कारः एव इदानीं संस्कारदृष्ट्या यदा पश्यामः यत्र चक्षुरादिप्रमाणद्वारा विज्ञानप्रतिपत्तिः तत्रैव संस्कारः उदेति अनन्तरं संस्कारेण पुनः कार्यं च सृजति एवमेव संस्कारस्य प्रयोजनमपि दृष्टं भवति सुषुप्ति आदौ कार्यदृष्ट्या मनाति अन्य इन्द्रियाणां मनः एवं चक्षुरादि इन्द्रियाणां प्रवृत्त्यभावात् तत्र संस्कारमात्रशेषं भवति कार्यं किमपि न करोति सुषुप्त्यादौ च अहङ्कारादि विक्षेपसंस्कारमात्रं स्थित्वा पुनरुद्भवति पुनः उत्पत्तिर्भवति अतः किं वक्तव्यम् एतेभ्यः संस्कारादिभ्यः भिन्नं किमपि अस्ति यस्मिन् स्थित्वा पुनः पुनः उत्पद्यते इत्यतः नैसर्गिकोऽपि अहङ्कारममकारात्मको नैसर्गिकः अयम् अहङ्कारममकारात्मकः अहं करोति अहमहमिति अहं करोति अहं नाम भवति अहं करोति अहमेव कर्ता इति मन्यते एवं ममकारात्मकः ममकारोऽपि भवति ममकारः तदनुकारप्रत्ययः ममकार इत्युक्ते मम इति अभिमानः मे मम सम्बन्धः मामकीकाः इति अभिमानः मदीयम् इति अभिमानः तु मनुष्यादि अभिमानो अयमेव मनुष्यादि अभिमानः एतादृशः एव भवति अतः नैसर्गिकोऽपि अहङ्कारममकारात्मको मनुष्यादि अभिमानो मनुष्यादि अभिमानः नैसर्गिकः लोकव्यवहारः अयं पदप्रयोगः भाष्ये वर्तते नैसर्गिकोऽयं लोकव्यवहारः अहमिदं मम इदमिति नैसर्गिकोऽयं लोकव्यवहारः इति वाक्यमस्ति
तस्यैव अर्थः क्रियते। तो नैसर्गिकः अहम् इति अहंकारात्मकः ममकारात्मकः लोकव्यवहारः स लोकव्यवहारः मिथ्याज्ञाननिमित्तः उच्यते। अत एव मिथ्याज्ञाननिमित्तः इति वक्तव्यम्। केवलं संस्कारमात्रेण इदं भवति इति वक्तुं न शक्यते। कुत इत्युक्ते सुषुप्तादौ अपि संस्कारसत्त्वात् तत्रापि तद् वक्तव्यं भवेत्, किन्तु तत्र न दृश्यते। अतः संस्कारादिभ्यो संस्कारादिभ्यो अन्यत् किञ्चित् भवेद् यत्र यस्मात् पुनर्भवति सर्वं संस्कारादि संस्कारादय सर्वे यस्मात् पुनर्भवति। संस्कारा स्वयं संस्कारे एव स्थित्वा तस्मात् उद्भवनं तस्य न भवति। अतः भिन्नादेव कारणात् अन्यत् कारणमस्ति, भिन्नादेव कारणात् तस्य उत्पत्तिर्भवति इति वक्तुं युक्तम्। अत एव लोकव्यवहारः नैसर्गिकः, नैसर्गिकः इत्युक्ते निर्निमित्ता इव भाति अयं लोकव्यवहारः। आजन्मतः समानः प्रवर्तते, अतः नैसर्गिकः निसर्गतः जन्मतः एव सिद्धः। न पुनरागन्तुकत्वेन, आगन्तुकत्वेन सिद्धः न, आगन्तुकत्वेन भवति इत्युक्ते कदाचित् भवति केनापि कारणेन दृष्टं भवति, अनन्तरम् अदृष्टं भवति, न दर्शनगोचरतामापत्यते। तु न पुनरागन्तुकेन, आगन्तुकश्चेत् तदा भवेत्। यदा यथा अहङ्कारादीनाम् आगन्तुकत्वं वदामः, तत्र कदाचित् अहङ्कारस्य उत्पत्तिः कदाचित् न भवति, एवम् अहङ्कारादिराहित्यमपि कदाचित् अनुभूयेत, किन्तु तथा न अनुभूयते। अतः आगन्तुकत्वेन न भवति, आगन्तुकः न भवति। यदा अनादि मिथ्याज्ञाननिमित्तः एव अयं व्यवहारः नैसर्गिकः लोकव्यवहारः। तेन नैसर्गिकत्वं नैमित्तिकत्वेन न विरुध्यते। अत एव नैसर्गिकत्वं नैसर्गिकत्वं नैमित्तिकत्वेन न विरुध्यते। नैसर्गिकस्य नैमित्तिकस्य च विरोधः पूर्व प्रदर्शितः। यद् नैसर्गिकं भवति तद् नैमित्तिकं न भवति इति प्रदर्शितं पूर्वमेव। नैमित्तिकमिति कारणात् न भवति, निसर्गतः आगच्छति चेत् तस्य कारणं वक्तव्यं न वक्तव्यं न। यदि कारणं वदामः तत्र नैसर्गिकत्वं न भवेत्। नैसर्गिकजन्मतः निष्कारणादेव उत्पत्तिः इति मन्तव्यं भवति, तत्र नैमित्तिकत्वं कथं भवेत्, अज्ञानस्य नैमित्तिकत्वं कथं भवेत्। अतः द्वयोरपि एवं समाधानं भवतु, द्वयोर्वैरुध्यं नास्ति इति। कुतः वैरुध्यं नास्ति इति, नैसर्गिकत्वेपि अहङ्कार ममकारादीनां एवम् अविद्यानिमित्तत्वात्, अविद्यानिमित्त अभावे नैसर्गिकत्वेनापि तद् ज्ञातुं न शक्यते। अतः काचित् अवस्था अविद्या अवस्था अस्ति, तस्यां सत्यामेव एतत् सर्वं न विरुध्यते। नैमित्तिकत्वमपि अस्ति, नैसर्गिकत्वमपि अस्ति इति अस्यैव विवरणं पश्यति। सुषुप्तादौ इत्यादि तत्रापि अविद्याशक्तिः संस्कारशेषं तिष्ठति, न संस्कारादयः एव अज्ञानमित्यर्थः। तत्रापि सुषुप्त्यादौ सुषुप्तौ अविद्याशक्तिः संस्कारशेषं तिष्ठति, संस्कारशेषेण सह अविद्याशक्तिः तिष्ठति। अविद्याशक्तिं विना तत्सम्बन्ध सञ्जातसंस्काराः न तिष्ठन्ति। अविद्यासम्बन्धेन सञ्जाताः ये संस्काराः ते अविद्यां विना कथं तिष्ठेयुः। अतः एव तेन कदापि कार्यं न करिष्यन्ति, तथैव
तत्र सुषुप्तादो अपि न स्थास्यन्ति तत्र अविद्या शक्ति संस्कार शेषेण तिष्ठदेव अन्यथा कार्यं न भवति इदानीम् अविद्या संस्काराः अविद्यायाम् उत्पन्नाः संस्काराः अविद्यां विना कथं कार्यं कुर्युः कथम् उत्थापनं भवति इति तेषाम् इत्यभिप्रायः तत्रापि अविद्या शक्ति संस्कार शेषं तिष्ठति न संस्कारादयः एव अज्ञानमिति अतः एव संस्कारादयः एव न ज्ञानम् यदि संस्कारादयः अज्ञानं भवेत् जीवन्मुक्तस्य जीवनं दुष्करं भवेत् जीवनस्य कल्पना न भवेत् यदा अविद्यानाशेन तज्जसंस्काराणां नाशात् पुनः आहारविहारादिव्यवहारः न सिद्ध्यति अदेव अविद्यायाः पृथक् अज्ञानस्य पृथक्त्वं तत्कार्याणां संस्कारादीनां च पृथक्त्वं वक्तव्यम् अतः संस्कारादय एव अज्ञानमिति न वक्तव्यम् इत्यर्थः अज्ञाननाशे प्रारब्धवशात् पूर्वसंस्काराः संस्कारानुसारेण तत्र कार्यं कुर्वन्त्येव तदग्रे चर्चा भवति तद्विषये तत् कथमिति पृच्छति पूर्वपक्षः न तावत् सुषुप्तौ स्वयं प्रकाशब्रह्मस्वरूपानवभासः पुरुषान्तरसंवेदनवत् द्रष्टुर्भिन्नत्वादिति शक्यं वक्तुम् एकत्वश्रुतेः सुषुप्तौ किं भवति इत्युक्ते एकी भवति न पश्यति इत्याहु एकी भवति इति प्रयोगः तत्र एकायनप्रक्रिया इति एका प्रक्रिया अस्ति बृहदारण्यकोपनिषदि तत्सर्वम् एकम् एकायनम् एकायनदृष्ट्या पश्यामः रूपाणि सर्वाणि चक्षुरेव इति चक्षुषि रूपाणां समवायः एवमेव सुषुप्त अवस्थायां सुषुप्ति अवस्थायां मन प्रचारः नास्ति इति तत्र सर्वेषां लयः एकत्वबोधः तदेव श्रुतौ अद्वैत सलिल एक अद्वैतो भवति इति श्रुतौ वाक्यमस्ति सुषुप्ति अवस्था विचार प्रसंगः तत्रापि उक्तम् अद्वैतः एको भवति इति अद्वैतः एको भवति अतएव कारणात् न किञ्चित् अवेदिष्म अद्वैतत्वादेव तत्र विभागः नास्ति विभागश्चेदेव यत्र द्वैतमिव भवति इत्यादि विधया अन्यः अन्यं पश्येत् किन्तु तत्र विभागः नास्ति इति कृत्वा अद्वैत सलिल एकद्रष्टो अद्वैतो भवति इति उक्तं यथा तदेव अत्रापि भवति इति स्वयं प्रकाश ब्रह्मस्वरूप अनवभासः पुरुषान्तरसंवेदनवत् द्रष्टुर्भिन्नत्वादिति यं स्वयं प्रकाश ब्रह्मस्वरूप अनवभासः सुषुप्ति आदौ न पृथक् अस्ति यदा पुरुषान्तरसंवेदनवत् एकस्य पुरुषस्य ज्ञानं तत् तस्मिन् पुरुषे तिष्ठति अन्यस्मिन् पुरुषे न तिष्ठति अतः एकः पुरुषः अन्यं पुरुषं न जानाति अथवा एकैकस्य पुरुषस्य ज्ञानम् अन्यत्र न संक्रमते तत्र अतः पुरुषान्तरसंवेदनवत् इत्युक्तं स्वयं प्रकाश ब्रह्मस्वरूप अनवभास स्वयं प्रकाशे सत्त्वेऽपि ब्रह्मस्वरूपस्य अवभासः न भवति अनवभासः तथैव तत्र एकत्वम् अङ्गीकार्यम् द्रष्टुर्भिन्नत्वादिति शक्यं वक्तुं कुत इत्युक्ते द्रष्टुर्भिन्नत्वात् द्रष्टा भिन्ना अस्ति अत एव पुरुषान्तरसंवेद्य ज्ञानं पुरुषान्तरसंवेद्यं न भवति एकस्य पुरुषस्य संवेद्यं ज्ञानम् अन्यस्य पुरुषस्य ज्ञानरूपेण न भवति विषयगोचरतां नायाति अत एव द्रष्टुभिन्नत्वादिति शक्यं वक्तुम् एकत्वश्रुतेः नापि मिथ्याज्ञानप्रतिबन्धात् तत्र तस्य अभावात्
नापि मिथ्याज्ञान प्रतिबंध मिथ्याज्ञान प्रतिबंधात् तत्र एकत्वं भवति स्वयं प्रकाश स्वरूप अनवभासश्च भवति इत्यपि वक्तुं न शक्यते कुतः तत्र तस्य अभावात् मिथ्याज्ञान प्रतिबंधस्य अभावात् सुषुप्तौ मिथ्याज्ञानं नास्ति केवलम् अज्ञानमेव अस्ति तत्र कार्यं न दृश्यते अहम् ममादि व्यवहारः तत्र नास्ति अतः तद् प्रतिबंधकाः प्रतिबंधा तत्र तस्य अभावादित्युक्तं तत्प्रतिबन्धात् नापि तत्प्रतिबन्धात् प्रतिबन्धात् न भवति अतः मिथ्याज्ञानप्रतिबन्धात् ज्ञानं न भवति तत्र एकत्व अनुभवः इत्यादि अपि वक्तुं न शक्यते कुत्र सुषुप्तौ अतः तत्र मिथ्याज्ञानप्रतिबन्धात् न भवति तत्र तस्य अभावात् मिथ्याज्ञानस्य अभावः तद् द्वैतदर्शनस्य अध्यासादि रूपस्य अभावात् अनन्तरं नापि तत्संस्कारप्रतिबन्धात् संस्कारप्रतिबन्धः इत्युक्ते अविद्यायाः संस्कारः वा मिथ्याज्ञानस्य संस्कारः तेन आत्मनः अवभासनं प्रतिबध्नादि इति इत्यपि वक्तुं न शक्यते तत्संस्कारप्रतिबन्धेन आत्मनः स्वरूप अनवभासः इति वक्तुं न शक्यते कुतः भ्रांति संस्काराणां तत्व अवभास प्रतिबंधकत्व अभाव अयम् श्रद्धेयः विषयः इदानीं संस्काराः अविद्या संस्काराः आत्मानं बध्नन्ति वा न वा इति संशयः तत्र चर्चा प्रचलति इदानीं ता बध्नन्ति वा न वा इति पूर्वपक्षेण यदुक्तं पूर्वक्षणम् अभिप्रायेण तत्र अज्ञानं मास्तु अग्रहणमिथ्याज्ञानसंस्कारेभ्यः एव कार्यं साधयामः अज्ञानस्य पृथक् कल्पना मास्तु इति अभिप्रेतं तैः किन्तु तद् तथा न भवति इति तस्य समाधानम् एवमस्ति तत्संस्कारप्रतिबन्धादपि आत्मज्ञानप्रतिबन्धः न भवति मिथ्यासंस्काराणां प्रतिबन्धात् आत्मनः प्रतिबन्धः इति न भवति कुतः भ्रान्तिसंस्काराणां तत्त्व अवभासप्रतिबन्धकत्वभावात् भ्रान्तिसंस्काराः ये सन्ति सर्पादिभ्रान्तिसंस्काराः वा शरीरादि भ्रान्तिसंस्कारः वा एते संस्काराः तत्त्व अवभासप्रतिबन्धकत्वं न कुर्वन्ति ते तत्त्व अवभासप्रतिबन्धकाः न भवन्ति कुतः इत्युक्ते सत्स्वभिरजतभ्रमसंस्कारेषु शुक्तिका अवबोधदर्शनात् नापि अग्रहणप्रतिबन्धात् अग्रे अस्ति कारणं किमित्युक्ते एते संस्काराः अविद्यासंस्काराः कार्यसंस्काराः एते भ्रान्तिसंस्काराः भवन्ति एते भ्रान्तिसंस्काराः भ्रान्तिसंस्काराः तत्त्व अवभासप्रतिबन्धकाः न भवन्ति तत्त्व अवभासप्रतिबन्धक अनन्तरमेव भ्रान्तिसंस्काराणां प्रवृत्तिः अतः रज्जुं न जानाति यः सैव तत्र सर्पं पश्येत् अतः तदन्यः विषयः सर्वदा नापि संस्कारः सस्वपि रजतभ्रमसंस्कारेषु शुक्तिका अवबोधदर्शना इदानीं रजतभ्रमसंस्कारः जातः कथं जातः शुक्तिकायां रजतं दृष्ट्वा इदं रजतमिति ज्ञानम् अभवत् ज्ञानानन्तरं तस् ज्ञानम् इत्युक्ते तस्य संस्कारः कुतः कारणं किमित्युक्ते स रजतभ्रमं स्मरति मम इदानीमेव रजतभ्रमम् अभवत् वस्तुतः रजतं तत्र नास्ति तथापि मया रजतं दृष्टम् इति तद् रजतविषये तस्य संस्कारः
मनसि तिष्ठति सर्व संस्कार अन्यत्र अन्यत्र सर्वत्र एवमेव तत् तत्र तिष्ठति अतः रजत संस्कारेषु सस्वपि रजत संस्कारेषु मनस मनसि तिष्ठसु श्रुति शुक्ति का अवबोध दर्शना तदेव शुक्ति का अवबोधनमपि भवति इदानीं रजत दर्शनानन्तरं तस्य विस्मरणं न जातं स्मरणमस्ति स्मरणमस्ति इत्यर्थः संस्कारः सन्ति संस्कारजन्यं ज्ञानं स्मृतिः इत्युच्यते अतः स्मरणमस्ति पुनः पुनः स स्मरति मया रजतं दृष्टं तद् सत्यं नास्ति इति स्मर्यमाणः स्वयं तत्रैव शुक्तिकादिस्थाने वा स्वयमेव तत्र ज्ञानं ब्रह्मज्ञानं स्वीकृतवान् इति स्वयमेव अनुभवति अतः रजतभ्रमसंस्कारेषु सस्वपि शुक्तिकायाः वस्तुस्वरूप अवभासनदर्शनात् रजतसंस्कारा एव ज्ञानं प्रतिबध्नादि इति वक्तुं न शक्यते ज्ञातः विषय को अभिप्राय अभिप्राय मुख्य विषय ज्ञातव्य इदानीं कदाचित् बहवः वदन्ति यदि शरीरादि अभिमानः अस्ति शरीरादि अभिमानः अध्यासः अस्ति चेत् किमपि कर्तुं न शक्यते किमपि इत्युक्ते वेदान्तादि अध्ययनं तद्विषये ब्रह्म अवबोधः इत्यपि इति किमपि न भवति प्रथमम् अध्यासादीनां निवारणं कर्तव्यम् अनन्तरमेव ब्रह्म अवबोधः भवति इति अयं पक्षः प्रसिद्धः पक्षः युक्ति अनुसारेण एवं भवति इति भाति सर्वेषां शरीरादिसंस्काराणां नाशात् आत्मनः ज्ञानं भवति हा एवं चेत् तथा वक्तुं शक्यते किम् एते संस्काराः एव अग्रहणमिथ्याज्ञानसंस्काराः एव आत्मानं प्रतिबध्नन्ति तेषां निवारणे संस्काराणां निराकरणे निवारणे सति आत्मनः ज्ञानं भवति किन्तु एतत् सत्यं न एवं न भवति रजतसंस्कारसत्त्वेऽपि रजतसंस्कारसत्त्वेऽपि भ्रमदृष्ट रजतसंस्कारसत्त्वेऽपि शुक्तिका अवबोधः जायते इदानीं मया सर्पः दृष्टः सर्पज्ञानवान् अस्मि सर्पं स्मरामि इदानीमेव मया दृष्टं शरीरे कम्पनादिकम् अद्यापि न समाप्तः शरीरे कम्पनादिकमपि प्रचलति तत् सर्वं स्वीकृत्य अङ्गीकृत्यैव तस्य रज्जुज्ञानं भवति रज्जुज्ञानकाले सर्पादिभ्रमः नास्ति किन्तु सर्पादिभ्रमसञ्जातसंस्कारः अस्ति तद् सत्त्वेव भवति यदि एते संस्काराः एव आवरणं कुर्वन्ति इति वदेत् तदा किं भवेत् एतेषां संस्काराणां सत्त्वे वस्तुतः ज्ञानं कदापि न भवेत् प्रथमं तेषां संस्काराणां नाशः अनन्तरमेव वस्तुस्वरूपज्ञानं भवेत् इति स्थितिः इति आपदेत् किन्तु तथा न दृश्यते अस्माकम् अनुभवः तथा न अतः यद्यपि एतयो विरोधः सर्पज्ञानस्य रज्जुज्ञानस्य च विरोधः अस्ति अन्यस्मिन् अन्यबुद्धिः अतस्मिन् तद्बुद्धिरिति विरोधः अस्ति किन्तु तथापि ये सर्पसंस्काराणां सत्त्वेऽपि यथार्थरज्जुज्ञानं भवति अनन्तरम् इयं रज्जुरिति तदा किं जायते इत्युक्ते सर्पसंस्काराणां सत्त्वेऽपि इदानीं सर्पसंस्काराः कार्यं न कुर्वन्ति सर्पसंस्काराणां कार्यं किमासीत् भयादिकमासीत् सर्पदर्शनानन्तरं भयादिकमासीत्
सर्पदर्शनानन्तरं यद् भवति तद् इदानीं न भवति, किन्तु सर्पदर्शनसंस्काराः तत्र सन्ति। एवमेव शरीरे स्थित्वा एव ज्ञानं प्राप्तुं शक्नोति, शरीरस्थः एव ज्ञानं प्राप्नोति। शरीरसंस्कारान् नाशयित्वा ज्ञानप्राप्तिमपि न शक्यते। अतः ज्ञाने प्राप्तेपि संस्काराः पूर्वतिष्ठन्ति, ते संस्काराः अपि किञ्चित् कार्यं कुर्वन्ति, यदा प्रारब्धादिशेषकार्यं कुर्वन्ति, किन्तु पूर्ववत् न भवति। यथा रजत सर्पसंस्काराः पूर्ववत् भयादिकं जनयितुं न पारयन्ति, ते भयादिकं जनयितुम् असमर्थाः भवेत्, एवमेव भवेत्। अतः अत्रापि यद्यपि शरीरे स्थित्वा ज्ञानं भवति, तथापि तद् शरीरस्थितिसंस्काराणां ज्ञानेन विरोधः न भवति, तेषां सत्त्वे एव ज्ञानं जायते। अतः तत्र अत्रापि वक्तव्यं भवति, ये संस्काराः सञ्जाताः ततः पृथक् एव अज्ञानमस्ति इति, अन्यथा संस्काराणां सत्त्वे भवेत्, संस्काराणाम् अभावे न भवेत्। इदानीं संस्काराणां सत्त्वेपि न भवति, संस्काराणां सत्त्वेपि भवति। अतः सर्पसंस्काराणां सत्त्वेपि रज्जोः यथार्थज्ञानं प्राप्यदेव। अतैव तत्र संस्काराः आवरणं कुर्वन्ति इति न वदामः, पक्षः समीचीनः न। संस्काराः एव आवरणं कुर्वन्ति, संस्काराः सन्ति तथापि ते कार्यं न कुर्वन्ति, तथा तदेव अस्ति। स्मृतिमात्र न, संस्कारः एव संस्कारादेव भवति। स्मृतिः तु संस्कारजन्यकार्यमस्ति, यत्र स्मृतेरावश्यकता तत्र स्मृतिर्जन्यते, अन्यथा संस्कारः तिष्ठति एव। आवश्यकता चेत् स्मृतिरागच्छति निमित्ते प्राप्ते, अन्यथा स्मृतिं विनापि संस्कारः तिष्ठन्ति। संस्कारसत्त्वे एव स्मृतिर्भवति, किन्तु स्मृति अभावे संस्कार अभावः इति न, कार्याभावे कारणाभावः न भवति, कारणाभावे कार्याभावः भवति। तदा स्मृतिजन्यं ज्ञानं, स्मृतिजन्यं संस्कारः, अनन्तरं स्मृतेः कारणं भवति। अतः एक प्रथम स्मृतेः जन्यसंस्कारः पुनरपि स्मृतेः कारणं भवति, तत्र विरोधः नास्ति। कारणकार्यं पूर्वापरभावेन तिष्ठन्ति, अत्र विशेषः अपि कोऽपि नास्ति। स्मृत्या भयमनुभवामः कदाचित्, सर्पस्य स्मृतिरागच्छति चेदपि भयमनुभवामः, यदा भूत प्रेतादीनां स्मृतिरागच्छति रात्रौ तथापि भयमनुभवामः, बहिः गत्वा भूतादीन् दृष्ट्वा भूतानि दृष्ट्वापि तदा पश्यामः। किन्तु तत्र संस्कारस्य विशेषता विशेषकार्यं किमपि नास्ति, अत्र संस्कारसत्त्वेपि ज्ञानं भवति, अयं विशेषः। संस्कार अभावात् ज्ञानं भवति न, संस्कारसत्त्वेपि ज्ञानं भवति, रजतसंस्कारसत्त्वेपि शुक्तिकाया ज्ञानं भवति, एवमेव सर्वत्र दृश्यते। अतः संस्कार एव आवरणं करोति इति वक्तुं न शक्यते इत्यभिप्रायः। यदि संस्कारः एव आवरणं करोति चेत् तत्र यथार्थज्ञानं न भवेत्, संस्कारसत्त्वादेव संस्कारस्य नाशानन्तरमेव यथार्थज्ञानं प्राप्नोति, किन्तु संस्कारस्य ज्ञानं विनापि यथार्थज्ञानं प्राप्नोति, तत् सत्त्वेव प्राप्नोति। अतः एव जीवन्तः एव मनुष्याः ज्ञानं प्राप्नुयुः, तदनुभवमपि प्राप्नुयुः, तदेव भवति। सम्पूर्णसंस्कारनाशे शरीरस्य स्थितिरेव न भवेत्, अतः अयं विशेषः अत्र ग्रहणीयः। सत्स्वपि रजत
भ्रम संस्कारेषु शुक्तिका अवबोध दर्शनात् इत्यस्य अयम् अर्थः यद्यत संस्काराः न शुक्तिकाम् आवृणोति यद् संस्काराः न आवृणोति के संस्काराः किं कुर्वन्ति संस्काराः तावत् तिष्ठन्ति किन्तु शुक्तिका अवबोधन सम्बन्धेन संस्काराणां सम्बन्धः नास्ति तदा शुक्तिका अवबोधः तत्सम्बन्धि अज्ञानस्य निवारणेन भवति संस्काराणां निवारणेन न शुक्तिका सम्बन्धि अज्ञान निवारणे शुक्तिका अवबोधः तत्सम्बन्धि ज्ञानम् अभवत् शुक्तिका सम्बन्धि ज्ञानम् अभवत् तदेव तद् कार्यं भवति तथापि रजतभ्रमः पूर्वजातः रजतभ्रमः ससंस्कारः संस्काररूपेण तिष्ठति पुनरपि तस्य कार्यमपि वक्तुं शक्यते सर्वं स्मृत्वा वदति एवम् अहङ्काररूपेण अपि अहमहमिति निरन्तर आवृत्य सन्दत्या अहमहमिति व्यवहारः तत्रैव तिष्ठति पूर्वपूर्वसंस्कार संस्कारोत्तरोत्तरसंस्कारः यदि निरभिमानस्य अभ्यासं करोति कोऽपि तस्य अभिमानस्य दृढता सामर्थ्यं न्यूनीभवति न्यूनीभवन् दृश्यते किन्तु यदि अभ्यासं न करोति चेत् तत्रैव अहङ्कारे दृढता वर्धते च एवमेव सर्वत्र भवति अतः तस्य नाशः आवश्यकः न अन्यथापि भवति अनन्तरम् अन्यः पक्षः नापि अग्रहणप्रतिबन्धात् अग्रहणेन स्वरूपप्रतिबन्धः भवति आवरणं भवति इत्यपि नापि अग्रहणप्रतिबन्धात् कुतः स्वरूपग्रहणस्य नित्यत्वात् स्वरूप अग्रहणम् इति वक्तुं न शक्यते स्वरूपग्रहणस्य नित्यत्वात् सामान्येन आत्मनः ज्ञानं सर्वदा अस्ति एव अतः स्वरूपग्रहण अभावः इति न भवति नापि अग्रहणप्रतिबन्धा स्वरूपग्रहणस्य नित्यत्वा स्वयं प्रकाशमाने संवेदने तद्विषय कादाचित् अग्रहणस्य अप्रतिबन्धकत्वा तत्र एव विस्तारः आत्मनः स्वरूपं स्वयं प्रकाशमानं स्वयं प्रकाशमाने संवेदने चैतन्ये निरन्तरं स्वयं प्रकाशमाने संवेदने सति सत्त्वे तद्विषय कादाचित्क अग्रहणस्य तद् स्वयं प्रकाशनविषय कादाचित्क अग्रहणस्य विना कारणं कुत्रापि अग्रहणं भवति कादाचित्क कदाचित् भवति तस्य अग्रहणस्य अप्रतिबन्धका तदग्रहणं तस्य स्वयं प्रकाशमानस्य नित्यवस्तुनः प्रतिबन्धकः न भवति तद् स्वयं प्रकाशमान संवेदने तद्विषय कादाचित्क अग्रहणस्य कादाचित्क अग्रहणं तस्य अप्रतिबन्धकत्वा तद् प्रतिबन्धकं न भवति नापि कर्मणां स्वरूप अवभासविरोधिना सर्वदा अणुमात्रस्यापि चैतन्यस्य अनवभासप्रसङ्गात् नापि कर्मण अन्येभ्यः कर्मभ्यः भवति आवरणमित्यपि न तस्य आत्मनः आवरणं यत्र कुत्रापि आवरणं भवति कर्मेभ्यः कर्मभ्यः भवति स्वरूप अवभासविरोधिन कर्मणां स्वरूप अवभासविरोधिन सर्वदा अणुमात्रस्यापि नापि कर्मणां स्वरूप अवभासविरोधिता तथा स्वरूप अवभासविरोधिता कर्मणां नास्ति स्वरूप अवभासस्य बाधनं कर्माणि कुर्वन्ति इति अपि न कुतः इत्युक्ते सर्वदा अणुमात्रस्यापि चैतन्यस्य अनवभासप्रसङ्गः तदा किं भवेत् कदापि चैतन्यस्य अनुभवः न भवेत् सर्वदा अणुमात्रस्यापि अणुमात्रः अल्पमात्रेणापि चैतन्यस्य अनवभासप्रसङ्गः सर्वदा अणुमात्रस्यापि चैतन्यस्य
अनवभास प्रसंग अवभास न भवेत्। अनवभास प्रसंगाद अणुमात्रस्यापि अनवभास प्रसंगाद इति भवति कर्मणा चेत्। एतत् सर्वं निराकृतम् इदानीं अग्रहण मिथ्याज्ञान तत्संस्कार कर्मणां आवरकत्वं नास्ति। अनन्तरं किं परिशिष्यते इत्युक्ते अज्ञानेऽपि तुल्यमिति चेत् एतत् सर्वं भवद्भिरुक्तं भवद्भिरुक्ताः ये तर्काः उपस्थापिताः ये तर्काः एतत् सर्वं अज्ञानेऽपि तुल्यमेव अज्ञाने अङ्गीकृतेऽपि एतत् सर्वं भवति एव ये तर्काः उपस्थापिताः सर्वे तर्काः अत्रापि भवितुमर्हन्ति। कुतः न इति संशयः मध्ये संशयः प्रश्नः न अज्ञानकल्पने विशेषः इदानीम् अज्ञानकल्पने वेदान्तसिद्धान्तानुसारेण विशेषः कः इत्युच्यते एते सर्वे आत्मनः आवरणं न कुर्वन्ति किन्तु अज्ञानमेव कुर्वन्ति। तत्र कारणं तस्य स्वविषय चैतन्य अवभासं प्रति अप्रतिबन्धकत्वात् तस्य स्वविषय चैतन्य अवभासं प्रति अज्ञान स्वविषय चैतन्य अवभासं प्रति अप्रतिबन्धकत्वात् अज्ञाने एतत् सर्वं न भवति। कुतः इत्युक्ते स्वरूप अवभास प्रतिबन्धकत्वम् अज्ञानस्य अङ्गीक्रियते किन्तु अहम् अज्ञः इति अनुभवस्य प्रतिबन्धः अज्ञानेन न भवति। अज्ञानम् अहम् अज्ञः इति अनुभवः अस्माकं सर्वेषाम् इदानीम् अहम् अज्ञः इति कथं जानाति अहमज्ञः इति चैतन्येन अज्ञानस्य प्रकाशने एव अहमज्ञः इति वदामि अन्यथा स्वविषयम् अज्ञानविषयचैतन्यस्य अवभासं न प्रतिबध्नाति अज्ञानम् अन्यस्य सर्वस्य स्वरूपस्य तु प्रतिबध्नाति किन्तु अज्ञानस्य अज्ञानविषये चैतन्यस्य अवभासः भवति एव। यदि अज्ञानविषयस्य प्रतिभासनं न भवति कः किं निवारयेत् किमर्थं निवारणाय प्रयत्नं कुर्यात्। भवान् स्वयं न जानाति अहम् अज्ञः इति न जानाति तदा तस्य निवारणार्थं प्रयत्नः कुर्यात् वा नैव कुर्यात् करोति अतः अज्ञानं जानाति। इदानीं संस्कृतभाषां न जानामि इति यस्य अनुभवः स संस्कृतभाषा अज्ञानस्य आवरणं करोति वा निवारणं करोति वा निवारणं करोति। कुतः इत्युक्ते संस्कृतभाषा अज्ञानस्य अवभासनं तत्र तस्य अस्ति न चेत् कथं कर्तुं शक्यते। अतः अज्ञान तो आत्मना स्वरूपमावृणोति कार्यदृष्ट्या तदा भवति किन्तु अज्ञानस्य अवभासनस्य आवरणं न करोति अज्ञानं तद् साक्षिणा स्वविषयचैतन्य अवभासं प्रति अप्रतिबन्धकत्वात् तत्र प्रतिबन्धकः न भवति। अत एव सर्वदा अणुमात्रस्यापि चैतन्यस्य अनवभासप्रसङ्गात् इत्युक्तं तु अणुमात्रस्यापि चैतन्यस्य अनवभासः अत्र न चैतन्यस्य किञ्चित् अवभासः अस्ति अहमस्मि इति ज्ञानं शुद्धमस्ति किन्तु अहं मनुष्योऽस्मि इति ज्ञानम् अज्ञानकार्यमस्ति। अहमस्मि इति एतावत् स्वरूपज्ञानं शुद्धं स्वरूपज्ञानं तद् अज्ञानं न आवृणोति इव तदेव अहमज्ञः इत्यपि स्वयं जानाति स्वयं जानाति इत्युक्ते तस्य आत्मसम्बन्धेन ज्ञानं भवति एव अहमज्ञः इति जानाति अत एव अज्ञाननिवारणाय प्रयत्नः क्रियते। इदानीम् अज्ञाननिवारणाय प्रयत्न अनुपपत्या अज्ञानस्य प्रकाशनम् अभवत् इत्येव ज्ञातव्यम् अत एव तत्र अप्रतिबन्धकत्वादित्युक्तं स्वविषय
चैतन्य अवभासं प्रति अप्रतिबंधकत्वा अज्ञानस्य तस्य इत्युक्ते अज्ञानस्य स्वविषय चैतन्य अवभासं प्रति अप्रतिबंधकत्वा तदेव आत्मनः नित्य चैतन्यत्वं नित्य प्रकाशदाश्च सिद्ध्यति अन्यथा चैतन्यस्य अनुभव एव न भवेत् पूर्वोक्तवत् किञ्चित् मात्रमपि चैतन्य अवभासं न भवति अस्माकं तु उपनिषदां वाक्यं प्रतिबोधविदितं मदं अमृतत्वं हि विन्दते आत्मना विन्दते वीर्यं विद्यया विन्दते अमृतम् इति वाक्यमस्ति बोधं बोधं प्रति यद् ज्ञायते प्रतिबोधविदितं यद् विद्यते तद् आत्मनः स्वरूपमेव इति ज्ञातव्यं तद् किञ्चित् मात्रेण स्वरूपदृष्ट्या स्वरूपस्य आवरणम् अभवत् किन्तु चैतन्यस्य आवरणं न अभवत् इत्येव अतः अत्र भेदः कृतः अतैव भाष्ये भाष्यकारेणापि उक्तम् अज्ञानम् आत्मनः स्वरूपमेव भवति इति वक्तुं न शक्यते इति बृहदारण्यकभाष्ये अस्ति तथैव ऐतरेयभाष्ये अपि अस्ति ऐतरेयभाष्ये प्रश्नभाष्ये इत्यादि आत्मना स्वरूपमेव ज्ञानमिति वक्तुं न शक्यते कुतः अहमज्ञः इति अनुभवदर्शनात् अहमज्ञः इति अज्ञानस्य वेद्यता निश्चीयते अज्ञानस्य वेद्यता अस्ति अज्ञानं जानामि कोऽपि पृच्छति भवान् जानाति ब्रह्म जानाति वा त्वरितमेव वदति न जानामि ब्रह्म इदानीं न जानामि इति कथनं सत्यं वा मिथ्या ब्रह्म न जानाति इति स वदति स सत्यं वा मिथ्या सत्यं मिथ्या न न विशेषज्ञानसामान्यज्ञानं त्यजतु इदानीम् अहं पृच्छामि भवान् ब्रह्म जानाति वा न वा न जानाति इत्येव उत्तरं भवति न जानाति इति उत्तरं सत्यं वा मिथ्या सत्यमस्ति कुतः ज्ञानं नास्ति इति स्वयं जानाति तदेव सत्यं भवति यद् जानाति तद् वदति चेत् सत्यं भवति यद् ज्ञात्वा अन्यथा वदति चेत् मिथ्या भवति अज्ञात्वा वदति चेत् तदपि मिथ्या भवति इदानीं यदा जानाति तदा वदति इदानीम् अहम् अज्ञः इति स्वयं जानाति अत एव सः वदति अहम् अज्ञः अहं ब्रह्म न जानामि इति वदति तत् सत्यमेव अत एव तद् ज्ञानम् इदानीं न ब्रह्म न जानामि इति वचनम् अस्तु स्वरूपतः ब्रह्मज्ञानस्य अभावः नास्ति अभावस्य अभावः स्वरूपतः ब्रह्मज्ञानमस्ति तथापि इदानीं तस्य अनुभवः ब्रह्म न जानामि इति अनुभवः स ब्रह्मो अस्तु किमपि अस्तु किन्तु सः सत्यं वदति तद् कथं भवति इत्युक्ते तद् अनेनैव प्रकारेण भवति आत्मनः नित्यज्ञानस्वरूपत्वात् अज्ञानस्यापि प्रतिभासनम् आत्मन एव भवति अतः प्रतिबोधविदितं मदं प्रतिबोधेन आत्मैव ज्ञायते घटज्ञानं भटज्ञानम् अठज्ञानं किमपि ज्ञानमस्तु ज्ञानं तु आत्मरूपेणैव अस्ति तत्र आवरणं भवति आवरणानन्तरं विक्षेपः भवति तत् सर्वम् अन्यत् किन्तु तत्रापि प्रतिबन्धकत्वं स्वविषये चैतन्य अवभासं प्रति अप्रतिबन्धकत्वात् कस्य अज्ञानस्य अज्ञानस्य आवरणत्वं विषयान्तरेण अस्ति किन्तु स्वविषये स्वीयम् आवरणं न करोति यदि तदा भवति चेत् सर्वं शास्त्रं व्यर्थं भवेत् कुत इत्युक्ते अहमज्ञः इति कोऽपि न अङ्गीकुर्यात् अहमज्ञः इति कोऽपि न अङ्गीकुर्यात् यदि अहमज्ञः इति न अङ्गीकुर्यात् किमर्थं कथं प्रयत्नः स्वाध्यायः प्रयत्नः एतत् सर्वं न भवति अतः सर्वं व्यर्थं भवति तथा नास्ति साधनादिकमपि न कुर्यात् अहम् अज्ञः अपि नास्मि अज्ञः इति न जानामि बहवः एवमेव
वदन्तः सन्ति ते तु स्वयमेव न जानन्ति, ते अज्ञाः वा न वा तत्रापि संशयः। एवं भवति चेत् कथं भवति, किन्तु तत्र संशयः न भवति। अज्ञः भवान् अज्ञः न वा इति संशयः नास्ति, स्पष्टता एव अस्ति। कस्मिन् विषये पृच्छति, त्वं जानासि किं, न जानामि इत्येव उत्तरं भवति, स्पष्टतया भवति, तत्र संशयः नास्ति। जानामि वा न जानामि वा इति संशयः नास्ति। अस्य को अर्थः? यद् ज्ञानं तस्य स्मरणं कदाचित् भवति कदाचित् न भवति, स्मरणविषयः अन्यः, किन्तु तद् दृष्टं वा न दृष्टं वा, इदानीं न्यूयार्क् नगरं दृष्टं वा न दृष्टं वा इति पृष्टे, तत्र दृष्टं वा न वा इति चिन्तयामि, इदानीं मया दृष्टं वा न वा इति व्यवहारः न भवति। दृष्टः चेत् दृष्टः इत्येव वदति, अदृष्टः चेत् अदृष्टः इत्येव वदति, किन्तु दृष्टः कदाचित् विशेष रूपं न स्मरेत्, तस्मरणसम्बन्धिविषयः, किन्तु दृष्टः चेत् दृष्टः एव, अदृष्टः अदृष्टः एव। अतः ज्ञातः ज्ञातः अज्ञातः अज्ञातः, किं रूपं ज्ञानम् अभवत् इति विषयः अन्यः, तद् विशेषविषयज्ञानं, विशेषविषयज्ञानम् अत्र नास्ति, किन्तु सामान्यं तु ब्रह्मज्ञानं मम नास्ति। इदानीं ब्रह्म किमिति सः न जानाति, ब्रह्मज्ञानं नास्ति इति स्पष्टमेव वदति, संशयः नास्ति, भ्रमः अपि नास्ति, असत्यवदनं मिथ्याभाषणमपि नास्ति। अतः अस्य प्रकाशनं केन भवति इति प्रश्नः। सर्वम् आवृतं भवति चेत् अहम् अज्ञः इति व्यवहारः केन भवति, व्यवहारस्य स्थितिरेव न भवेत्। कोऽपि स्वयं न जानीयात्, अतः अहं विषयान् न जानामि, विषयाणां बोधः मम नास्ति, तद्विषये बोधः नास्ति इति वदति। किन्तु अहम् अज्ञः इति विषयस्य ज्ञाने कस्यापि गुरोः समीपगमनम् आवश्यकं, गुरोः समीपं गत्वा अहम् अज्ञः वा न वा इति साधयतु, भवान् वदतु इति न पृच्छति। अतः अहम् अज्ञः अस्मि, मम अज्ञानस्य निवारणं करोतु इति वदति। अतः अयं विषयः ज्ञातव्यः। न च अज्ञानस्यैव कर्मणां नित्यवत् साक्ष्यचैतन्यावभास्यत। इदानीम् अग्रे पश्यन्तु, अज्ञानस्य तु नित्यसाक्षिभास्यता अस्ति, साक्षिचैतन्य अवभास्यता अज्ञानस्य अस्ति। कुत इत्युक्ते अहम् अज्ञः अहमज्ञः इति वदति, भाष्येपि एवमस्ति, अज्ञानः अज्ञानं कस्य इति चेत् इति पृच्छति एकः पृष्ठ तत्र। अनन्तरं तस्य उत्तरत्वेन भाष्यकार एवम् अवादिषु, यः त्वं पृच्छसि तवैव अस्ति इति, त्वं पृच्छसि अज्ञानं कस्य इति कुत्र अस्ति इति, अज्ञानं ज्ञात्वा पृच्छसि वा न अज्ञात्वा पृच्छसि, ज्ञात्वा पृच्छसि इतः तदेव अस्ति अज्ञानम्। अतः अत्रापि एतद्भवति, इतः परम् अज्ञानात् परं यद् कार्यं कर्म आवरणं मिथ्याज्ञानं संस्काराः स्मृतयः ये केऽपि सन्ति, यत्किञ्चिदपि अस्ति तत्सर्वं नित्यवद् साक्षिवेद्यता नास्ति, तेषां साक्षिवेद्यता नित्यता नास्ति। अत एव कदाचित् स्मरणं भवेत्, विस्मरणमपि भवेत्, अज्ञानस्य तु संशयः नास्ति। अन्येषु विषयेषु सर्वदा संशयः उत्पद्यते अस्पष्टज्ञानत्वात्, किन्तु अज्ञानविषये संशयः नास्ति। न च अज्ञानस्य इव कर्मणां नित्यवद् साक्षिचैतन्य अवभास्यत, नित्य साक्षिचैतन्य अवभास्यत नास्ति, अत एव तत्र संशयः जायते। पुनः अन्यप्रकारेण ज्ञातुमपि प्रयतते, यदसर्वमस्ति एकप्रकारेण ज्ञात्वा
अपर प्रकारेण ज्ञात प्रयतते कुतुक्ते त्र विशेष कॉपी सै स्मरण अस्त चेत जाना विस्मरण अस्त चेत भी जाना किंतु स्मरण विस्मरणयो संबंध कथम कथम अभवत स्मरण विस्मरण इत्यादि न जाना कुतुक्त सविशेष विषय सामान्य ज्ञानम भवति विशेष ज्ञानम न भवति अतः अज्ञानस्य इव कर्मणां नित्यवत् साक्षि चैतन्य अवभासित कस्यापि नास्ति स्वरूपस्य अस्तित्वमेव स्वीकरोति अनन्तरं अग्रे स्वरूप विमर्शन यदा करोति स्वरूपस्य कारणं किम् इत्यादि विमर्शन यदा करोति तदा विशेषः ज्ञातव्यः एवं अज्ञानस्य स्व आवरण प्रयोजनम अज्ञान स्वयं आवरण न करोति अज्ञान से स्व प्रतिबंधकत्वं नास्ति अतएव आवरण करोति अज्ञान आत्मस्वरूप से आवरण करोति इत्येव आत्मस्वरूप से आत्म सामान्य स्वरूप से न प्रत्यक्षिदि ब्रह्म रूपदायाः अवभासनं न करोति ब्रह्म रूपदा एव आवरण करोति तो आत्म चैतन्य से तो चैतन्य से सत्व अस्ति चैतन्य से आवरण कदापि न भवति स्वरूपदया विशेष ज्ञान से आवरण भवति एवमेव चैतन्य सत्वे ज्ञान सत्वम अवश्यं भवति अतएव पुनः अग्रे चिंतया ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः श्री गुरुभ्यो नमः हरिः।